भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वसङ्घानुभावेन सदा सोऽति भवन्तु ते सर्वपापस्य करणस्य कुशलस्य उपसम्पदा सचेतपर्योदपन् एतान् बुद्धशासनं सर्वे सत्ता सुखी भवन्तु सर्वे भवन्तु चक्षेमिनो सर्वे भद्राणि पश्यन्तु मा कञ्चित् दुःखमागमः सर्वे सत्ता सुखी भवन्तु सर्वे भवन्तु चक्षेमिनो सर्वे भद्राणि पश्यन्तु मा कञ्चित् दुःखमागमः सर्वे सत्ता सुखी भवन्तु सर्वे भवन्तु चक्षेमिनो सर्वे भद्राणि पश्यन्तु मा कञ्चित् दुःखमागमः। बोलिए साधु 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 साधु।